श्री नारायण हृदय स्तोत्रम्। ओम अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गवदिशिः अनुष्टुप् छन्दः श्री लक्ष्मी नारायणो देवता श्री लक्ष्मी नारायण प्रीत्यर्थ जपे विनियोगः। ओम नारायणः परम ज्योतिर्नित्य अंगुष्ठाभ्यां नमः। ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः। ओम नारायणः परो देव इति मध्यमाभ्यां नमः। ओम नारायण परम धामेति अनामिकाभ्यां नमः। ओम नारायणः परो धर्म इति अंगुष्ठकनिष्ठिकाभ्यां नमः। ओम विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः। एवं हृदयविन्यासः ध्यानम् उद्ददादित्यसङ्काक्षं पीतवासौ समुच्युतम् शङ्खं चक्रगदापाणिं ध्यायेद्लक्ष्मीपतिं हरिम्। ॐ नमो भगवते नारायणाय इति मन्त्रं जपेत्। ॐ श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षान् नारायण नमोस्तुते। नारायणादविधिर्जा आतो नारायणाश्चिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः साक्ष्यान् नारायण नमोस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोस्तुते। नारायणस्त्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां ध्यात्वा जपामि जनपावनं नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं तदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि देवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावद् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धितो भवेत् सद्यः सर्वथा सर्वदा विभो। पापी नामहमेकाग्र्यो दयालु नाम त्वमग्रणी दयनीयो मनस्त्योऽस्ति तव कोत्र जगत्यते।
त्वपाय्यमन्न सृष्टश्चेन्नस्यद्दादवदयालुता आमयोवान सृष्टश्चेद्योसध्यस्य वृथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव सर्वं मम देव प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठे शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदय स्तोत्रं यदि चैतद्विनाशकृत तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुधयति सर्वतः एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेति यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयं स्तोत्रं जपे नारायणं पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदयं जपेत् पुनर्नारायणहृदयं सम्पुष्टीकरणं जपेत् एवं मध्ये द्विवारेण जपे लक्ष्मीहृदयं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तत्तज्जपादिकं कुर्यात् एतत् संकलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत धारयेत् सुधीः यत्र तत्पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्याश्च सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तद्वित नारायण हृदयं इति नित्यं नारायण नमोस्तुते। नारायणः परम ज्योतिर्नित्य अंगुष्ठाभ्यां नमः। ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः। ओम नारायणः परो देव इति मध्यमाभ्यां नमः। ओम नारायण परम धामेति अनामिकाभ्यां नमः। ओम नारायणः परो धर्म इति अंगुष्ठकनिष्ठिकाभ्यां नमः। ओम विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः। एवं हृदयविन्यासः ध्यानम् उद्ददादित्यसङ्काक्षं पीतवासौ समुच्युतं शङ्खं चक्रगदापाणिं ध्यायेद्लक्ष्मीपतिं हरिम्। ॐ नमो भगवते नारायणाय इति मन्त्रं जपेत्। ॐ श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता
नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्याता नारायणः परः। नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायण परो बोधो विद्या नारायणः परा। विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायणादविधिर्जा आतो नारायणाच्छिवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः। बहिर्नारायणः साक्ष्यान् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं। सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणस्त्वमेवासि नारायण हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां ध्यात्वा जपामि जनपावनं। नानोपासनमार्गाणां भावकृद्भावबोधकः। भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य मम कामाद समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि देवतं। त्वदन्यं न हि जानामि पालकं पुण्यरूपकं। यावद् सांसारिको भावो नमस्ते भावनात्मने। तत्सिद्धितो भवेत् सद्यः सर्वथा सर्वदा विभो। पापी नामहमेकाग्र्यो दयालु नाम त्वमग्रणी। दयनीयो मनस्त्योऽस्ति तव कोत्र जगत्यते। त्वपाय्यमन्न सृष्टश्चेन्नश्यदादव दयालुता। आमयो वान सृष्टश्चेत् द्यौसध्यस्य वृथोदयः। पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक्। त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगति तले। त्वमेव माता च पिता त्वमेव। त्वमेव बन्धुश्च सखा त्वमेव। त्वमेव विद्या च गुरुस्त्वमेव। त्वमेव सर्वं मम देवदेव। प्रार्थना दशकं चैव मूलाष्टकमथापि वा। यः पठे शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदय स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं। लक्ष्मी क्रुधयति सर्वतः एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेति यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयं स्तोत्रं जपे नारायणं पुनः। पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदयं जपेत्। पुनर्नारायणहृदयं सम्पुष्टीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदयं हि तत्। लक्ष्मीहृदयं स्तोत्रं
सर्वमेतत् प्रकाशितम् तत्तज्जपादिकं कुर्यात् एतत् संकलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत धारयेत् सुधीः यत्र तत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्याश्च सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तद्वित नारायण हृदयम् इति नित्यं नारायण नमोस्तुते। नारायणः परम ज्योतिर्नित्य अंगुष्ठाभ्यां नमः। ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः। ओम नारायणः परो देव इति मध्यमाभ्यां नमः। ओम नारायण परम धामेति अनामिकाभ्यां नमः। ओम नारायणः परो धर्म इति अंगुष्ठकनिष्ठिकाभ्यां नमः। ओम विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः। एवं हृदयविन्यासः ध्यानम् उद्ददादित्यसङ्काक्षं पीतवासौ समुच्युतं शङ्खं चक्रगदापाणिं ध्यायेद्लक्ष्मीपतिं हरिम्। ॐ नमो भगवते नारायणाय इति मन्त्रं जपेत्। ॐ श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षान् नारायण नमोस्तुते। नारायणादविधिर्जा आतो नारायणाश्चिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः साक्ष्यान् नारायण नमोस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोस्तुते। नारायणस्त्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां ध्यात्वा जपामि जनपावनं नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं तदधिष्ठानमात्रेण
सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि देवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं। यावद् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धितो भवेत् सद्यः सर्वथा सर्वदा विभो। पापी नामहमेकाग्र्यो दयालु नाम त्वमग्रणी दयनीयो मनस्त्योऽस्ति तव कोत्र जगत्यते। त्वपाय्यमन्न सृष्टश्चेन्नश्यदादव दयालुता आमयो वा न सृष्टश्चेत् द्यौसध्यस्य वृथोदयः। पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठे शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मी हृदय स्तोत्रं यदि चैतद्विनाशकृत तत्सर्वं निष्फलं प्रोक्तं। लक्ष्मी क्रुधयति सर्वतः एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं। लक्ष्मी हृदयकं स्तोत्रं तथा नारायणात्मकं जपेति यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मी हृदयं स्तोत्रं जपे नारायणं पुनः। पुनर्नारायणं जपत्वा पुनर्लक्ष्मी हृदयं जपेत्। पुनर्नारायण हृदयं सम्पुष्टीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मी हृदयं हि तत् लक्ष्मी हृदयं स्तोत्रं सर्वमेतत् प्रकाशितं। तत्तज्जपादिकं कुर्यात् एतत् संकलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत धारयेत् सुधीः। यत्र तत्पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्याश्च सदा लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनाल्लोके धन्यो भवति तद्वित नारायण हृदयं इति नित्यं नारायण नमोस्तुते। नारायणः परम ज्योतिर्नित्य अंगुष्ठाभ्यां नमः। ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः। ओम नारायणः परो देव इति मध्यमाभ्यां नमः। ओम नारायण परम धामेति अनामिकाभ्यां नमः। ओम नारायणः परो धर्म इति अंगुष्ठकनिष्ठिकाभ्यां नमः। ओम विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः।
एवं हृदयविन्यासः ध्यानम् उद्ददादित्यसङ्काक्ष्यं पीतवासौ समुच्युतं शङ्खं चक्रगदापाणिं ध्यायेद्लक्ष्मीपतिं हरिम्। ॐ नमो भगवते नारायणाय इति मन्त्रं जपेत्। ॐ श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षात् नारायण नमोस्तुते। नारायणादविधिर्जा आतो नारायणाश्चिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः साक्षात् नारायण नमोस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोस्तुते। नारायणस्त्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञामशिरसां ध्यात्वा जपामि जनपावनं नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं तदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि देवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावद् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धितो भवेत् सद्यः सर्वथा सर्वदा विभो। पापी नामहमेकाग्र्यो दयालु नाम त्वमग्रणी दयनीयो मनस्त्योऽस्ति तव कोत्र जगत्यते। त्वपाय्यमन्न सृष्टश्चेन्नस्यदादव दयालुता आमयो वान सृष्टश्चेत् द्यौसध्यस्य वृथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठे शृणुया नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदय स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुधयति सर्वतः।
एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेति यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयं स्तोत्रं जपे नारायणं पुनः। पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदयं जपेत्। पुनर्नारायणहृदयं सम्पुष्टीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदयं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितम्। तत्तज्जपादिकं कुर्यात् एतत् संकलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत धारयेत् सुधीः। यत्र तत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्याश्च सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनाल्लोके धन्यो भवति तद्वित नारायणहृदयम् इति नित्यं नारायण नमोस्तुते। नारायणः परम ज्योतिर्नित्य अंगुष्ठाभ्यां नमः। ॐ नारायणः परं ब्रह्मेति तर्जनीभ्यां नमः। ॐ नारायणः परो देव इति मध्यमाभ्यां नमः। ॐ नारायण परं धामेति अनामिकाभ्यां नमः। ॐ नारायणः परो धर्म इति अंगुष्ठकनिष्ठिकाभ्यां नमः। ॐ विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः। एवं हृदयविन्यासः ध्यानम् उद्ददादित्यसङ्काक्ष्यं पीतवाससमुच्युतं शङ्खं चक्रगदापाणिं ध्यायेद्लक्ष्मीपतिं हरिम्। ॐ नमो भगवते नारायणाय इति मन्त्रं जपेत्। ॐ श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षात् नारायण नमोस्तुते। नारायणादविधिर्जा आतो नारायणाश्चिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः साक्षात् नारायण नमोस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं
सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोस्तुते। नारायणस्त्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां ध्यात्वा जपामि जनपावनं नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं तदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि देवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावद् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धितो भवेत् सद्यः सर्वथा सर्वदा विभो पापी नामहमेकाग्र्यो दयालु नाम त्वमग्रणी दयनीयो मनस्त्योऽस्ति तव कोत्र जगत्यते त्वपाय्यमन्न सृष्टश्चेन्नश्यत्तादव दयालुता आमयो वा न सृष्टश्चेद्यसध्यस्य वृथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव सर्वं मम देव प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठे शृणुया नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयस्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीक्रुधयति सर्वतः एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेति यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयं स्तोत्रं जपे नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदयं जपेत् पुनर्नारायणहृदयं सम्पुष्टीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदयं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तत्तज्जपादिकं कुर्यात् एतत् संकलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत धारयेत् सुधीः यत्र तत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्याश्च सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनान् लोके
धन्यो भवति तद्वित नारायण हृदयं नित्यं नारायण नमोस्तुते। नारायणः परम ज्योतिर्नित्य अंगुष्ठाभ्यां नमः। ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः। ओम नारायणः परो देव इति मध्यमाभ्यां नमः। ओम नारायण परम धामेति अनामिकाभ्यां नमः। ओम नारायणः परो धर्म इति अंगुष्ठकनिष्ठिकाभ्यां नमः। ओम विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः। एवं हृदयविन्यासः ध्यानम् उद्ददादित्यसङ्काक्षं पीतवासौ समुच्युतं शङ्खं चक्रगदापाणिं ध्यायेद्लक्ष्मीपतिं हरिम्। ॐ नमो भगवते नारायणाय इति मन्त्रं जपेत्। ॐ श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षात् नारायण नमोस्तुते। नारायणादविधिर्जा आतो नारायणाश्चिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः साक्ष्यान् नारायण नमोस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोस्तुते। नारायणस्त्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञामशिरसां ध्यात्वा जपामि जनपावनं नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं तदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि देवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावद् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धितो भवेत् सद्यः सर्वथा सर्वदा विभो। पापी नामहमेकाग्र्यो दयालु नाम त्वमग्रणी दयनीयो मनस्त्योऽस्ति तव कोत्र जगत्यते। त्वपाह्यमन्न सृष्टश्चेन्नस्यत्तादव दयालुता आमयो वान सृष्टश्चेत् द्यौसध्यस्य वृथोदयः पापसङ्घपरिक्रान्तः
पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव सर्वं मम देव प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठे शृणुया नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयस्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुधयति सर्वतः एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेति यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयं स्तोत्रं जपे नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदयं जपेत् पुनर्नारायणहृदयं सम्पुष्टीकरणं जपेत् एवं मध्ये द्विवारेण जपे लक्ष्मीहृदयं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तत्तज्जपादिकं कुर्यात् एतत् संकलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत धारयेत् सुधीः यत्र तत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्याश्चै सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तद्वित नारायण हृदयं नित्यं नारायण नमोस्तुते नारायणः परम ज्योतिर्नित्य अंगुष्ठाभ्यां नमः ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः ओम नारायणः परो देव इति मध्यमाभ्यां नमः ओम नारायण परम धामेति अनामिकाभ्यां नमः ओम नारायणः परो धर्म इति अंगुष्ठकनिष्ठिकाभ्यां नमः ओम विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः एवं हृदयविन्यासः ध्यानम् उद्ददादित्यसङ्काक्ष्यं पीतवासौ समुच्युतं शङ्खं चक्रगदापाणिं ध्यायेद्लक्ष्मीपतिं हरिम् ॐ नमो भगवते नारायणाय इति मन्त्रं जपेत् ॐ श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोस्तुते नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोस्तुते
नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षात् नारायण नमोस्तुते नारायणादविधिर्जा आतो नारायणाश्चिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः साक्षात् नारायण नमोस्तुते नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोस्तुते नारायणस्त्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां ध्यात्वा जपामि जनपावनं नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं तदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय न मे त्वदन्यः सन्त्राता त्वदन्यं न हि देवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावद् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धितो भवेत् सद्यः सर्वथा सर्वदा विभो पापी नामहमेकाग्र्यो दयालु नाम त्वमग्रणी दयनीयो मनस्त्योऽस्ति तव कोत्र जगत्यते त्वपाय्यमन्न सृष्टश्चेन्नश्यत्तादव दयालुता आमयो वा न सृष्टश्चेत् द्यौसध्यस्य वृथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव सर्वं मम देवदेव प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठे शृणुया नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदय स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुधयति सर्वतः एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेति यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयं स्तोत्रं जपे नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदयं जपेत् पुनर्नारायणहृदयं सम्पुष्टीकरणं जपेत् एवं मध्ये द्विवारेण जपे लक्ष्मीहृदयं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तत्तज्जपादिकं कुर्यात् एतत् संकलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्
गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत धारयेत् सुधीः। यत्र तत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्याश्च सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनान् लोके धन्यो भवति तद्वित् नारायण हृदयं नित्यं नारायण नमोस्तुते।